ओषधयः समोषधय ओषधयः संवदन्ते वदन्ते समोषधय ओषधयः संवदन्ते संवदन्ते वदन्ते सकुं संवदन्ते सोमेन सोमेन वदन्ते सकुं संवदन्ते सोमेन वदन्ते सोमेन सोमेन वदन्ते वदन्ते सोमेन सह सह सोमेन वदन्ते वदन्ते सोमेन सह सोमेन सह सह सोमेन सोमेन सह राज्ञा सह सोमेन सोमेन सह राज्ञा सह सह राज्ञा राज्ञेति राज्ञा यस्मै करोति करोति यस्मै यस्मै करोति ब्राह्मणो ब्राह्मणः करोति यस्मै करोति ब्राह्मणः करोति ब्राह्मणो ब्राह्मणः करोति ब्राह्मणस्तन्तं ब्राह्मणः करोति ब्राह्मणस्तं ब्राह्मणस्तन्तं ब्राह्मणो ब्राह्मणस्तकं राजन्तं ब्राह्मणो ब्राह्मणस्तकं राजन्तकं राजन् पारयामसि राजन्तकं राजन् पारयामसि राजन् पारयामसीति पारयामसि